বন্ধুরা, খুব তাড়াতাড়ি অর্থ, সুস্বাস্থ্য ও সমৃদ্ধি পেতে প্রতি শনিবার সকালে অথবা সন্ধেবেলা স্নান সেরে মাত্র 9 বার শ্রবণ করুন আমাদের এই ভিডিওতে দেওয়া শনিদেবের শক্তিশালী স্তোত্রটি। কিছুদিনের মধ্যেই ভগবান শনিদেবের আশীর্বাদে খুব তাড়াতাড়ি ফল লাভ করবেন আপনি, আর আপনার সমস্ত মনোকামনা পূরণ করবেন স্বয়ং শনিদেব। তবে কোনো গর্ভবতী মহিলা বা নিষ্ঠাহীন ব্যক্তি এই স্তোত্রটি কখনোই শ্রবণ করবেন না। তাহলে এবার আমরা পাঠ করছি শনিদেবের সেই শক্তিশালী স্তোত্রটি, আপনারা ভক্তি ভরে শ্রবণ করুন। খোড়হ শনিশ্চর বক্রচ্ছায়া হৃদয়নন্দনঃ মার্তণ্ড যতস্তা সৌরিং পাতঙ্গী গ্রহনায়ক ব্রহ্মণ ক্রূর কর্মা চ নীলবস্ত্রহঞ্জনদ্যুতি তদোসেতানি নমানি প্রণতোরুত্থায় যः পঠেत् বিসমস্তোऽপि ভগবাन् সুপ্ৰীতস্য জায়তে। গার্গশ্চ কৌশিকশ্চৈব পিপ্পলাদ মহামুনিः শনৈশ্চর কৃতান দশান সায়ন্তি ত্রয়স্মিতাः কোনস্থः পিঙ্গল বভ্রুः वृषो रौद्र हन्तको यमः सौरिः शनैश्चर मन्दः पिप्पलादेन संस्तुत। एतानि दश नामानि जपे दशत्थ सन्निधौ शनैश्चर कृता पीरा न कदाचित् भविष्यति। नमो जदक्षरं मात्रहीनं च भवेत् पूर्णं भवतु तं सर्वं तं प्रसादत् जनार्दन। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं मया देव परिपूर्णं तदस्तु मे। ॐ खोडः शनिश्चर वक्रच्छाया हृदयनन्दनः मार्तण्ड जतस्ता सौरिं पातङ्गी ग्रहनायक ब्रह्मण क्रूर कर्मा च नीलवस्त्रहञ्जनद्युति तदोसेतानि नमानि प्रणतोरुत्थाय जः पठेत् विषमस्तोऽपि भगवान् सुप्रीतस्य जायते। गार्गश्च कौशिकश्चैव पिप्पलाद महामुनिः शनैश्चर कृतान् दशान् सायन्ति त्रयस्मिताः कोनस्थः पिङ्गल बभ्रुः वृषो रौद्र हन्तको यमः सौरिः शनैश्चर मन्दः पिप्पलादेन संस्तुत। एतानि दश नामानि जपे दशत्थ सन्निधौ शनैश्चर कृता पीरा न कदाचित् भविष्यति। नमो जदक्षरं मात्रहीनं च भवेत् पूर्णं भवतु तं सर्वं तं प्रसादत् जनार्दन। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं मया देव परिपूर्णं तदस्तु मे। ॐ खोडः शनिश्चर वक्रच्छाया हृदयनन्दनः मार्तण्ड जतस्ता सौरिं पातङ्गी ग्रहनायक ब्रह्मण क्रूर कर्मा च नीलवस्त्रहञ्जनद्युति तदोसेतानि नमानि प्रणतोरुत्थाय जः पठेत् विषमस्तोऽपि भगवान् सुप्रीतस्य जायते। गार्गश्च कौशिकश्चैव पिप्पलाद महामुनिः शनैश्चर कृतान् दशान् सायन्ति त्रयस्मिताः कोनस्थः पिङ्गल बभ्रुः वृषो रौद्र हन्तको यमः सौरिः शनैश्चर मन्दः पिप्पलादेन संस्तुत। एतानि दश नामानि जपे दशत्थ सन्निधौ शनैश्चर कृता पीरा न कदाचित् भविष्यति। नमो जदक्षरं मात्रहीनं च भवेत् पूर्णं भवतु तं सर्वं तं प्रसादत् जनार्दन। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं मया देव परिपूर्णं तदस्तु मे। ॐ खोडः शनिश्चर वक्रच्छाया हृदयनन्दनः। मार्तण्डजतस्ता सौरिं पातङ्गी ग्रहनायक ब्रह्मन्न क्रूरकर्मा च नीलवस्त्रहञ्जनद्युति द्वादशेतानि नामानि प्रणतोरुत्थाय जः पठेत् विषमस्तोऽपि भगवान् सुप्रीतस्य जायते। गार्गश्च कौशिकश्चैव पिप्पलाद महामुनिः शनैश्चरकृतान् दशान् नशयन्ति त्रयस्मिताः कोनस्तः पिङ्गलबभ्रुः वृषो रौद्रहन्तो को यमः सौरिः शनैश्चरमन्दः पिप्पलादेन संस्तुत। एतानि दश नामानि जपेद्दशत्सन्निधौ शनैश्चरकृता पीरा न कदाचित् भविष्यति। नमो जदक्षरं मात्रहीनं च भवेत् पूर्णं भवतु तं सर्वं तं प्रसादत् जनार्दन। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं मया देव परिपूर्णं तदस्तु मे। ॐ खोडः शनिश्चर वक्रच्छाया हृदयनन्दनः मार्तण्डजतस्ता सौरिं पातङ्गी ग्रहनायक ब्रह्मन्न क्रूरकर्मा च नीलवस्त्रहञ्जनद्युति द्वादशेतानि नामानि प्रणतोरुत्थाय जः पठेत् विषमस्तोऽपि भगवान् सुप्रीतस्य जायते। गार्गश्च कौशिकश्चैव पिप्पलाद महामुनिः शनैश्चरकृतान् दशान् नशयन्ति त्रयस्मिताः कोनस्तः पिङ्गलबभ्रुः वृषो रौद्रहन्तो को यमः सौरिः शनैश्चरमन्दः पिप्पलादेन संस्तुत। एतानि दश नामानि जपेद्दशत्सन्निधौ शनैश्चरकृता पीरा न कदाचित् भविष्यति। नमो जदक्षरं मात्रहीनं च भवेत् पूर्णं भवतु तं सर्वं तं प्रसादत् जनार्दन। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं मया देव परिपूर्णं तदस्तु मे। ॐ खोडः शनिश्चर वक्रच्छाया हृदयनन्दनः मार्तण्डजतस्ता सौरिं पातङ्गी ग्रहनायक ब्रह्मन्न क्रूरकर्मा च नीलवस्त्रहञ्जनद्युति द्वादशेतानि नामानि प्रणतोरुत्थाय जः पठेत् विषमस्तोऽपि भगवान् सुप्रीतस्य जायते। गार्गश्च कौशिकश्चैव पिप्पलाद महामुनिः शनैश्चरकृतान् दशान् नशयन्ति त्रयस्मिताः कोनस्तः पिङ्गलबभ्रुः वृषो रौद्रहन्तो को यमः सौरिः शनैश्चरमन्दः पिप्पलादेन संस्तुत। एतानि दश नामानि जपेद्दशत्सन्निधौ शनैश्चरकृता पीरा न कदाचित् भविष्यति। नमो जदक्षरं मात्रहीनं च भवेत् पूर्णं भवतु तं सर्वं तं प्रसादत् जनार्दन। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं मया देव परिपूर्णं तदस्तु मे। ॐ खोडः शनिश्चर वक्रच्छाया हृदयनन्दनः मार्तण्डजतस्ता सौरिं पातङ्गी ग्रहनायक ब्रह्मन्न क्रूरकर्मा च नीलवस्त्रहञ्जनद्युति द्वादशेतानि नामानि प्रणतोरुत्थाय जः पठेत् विषमस्तोऽपि भगवान् सुप्रीतस्य जायते। गार्गश्च कौशिकश्चैव पिप्पलाद महामुनिः शनैश्चरकृतान् दशान् नशयन्ति त्रयस्मिताः कोनस्तः पिङ्गलबभ्रुः वृषो रौद्रहन्तो को यमः सौरिः शनैश्चरमन्दः पिप्पलादेन संस्तुत। एतानि दश नामानि जपेद्दशत्सन्निधौ शनैश्चरकृता पीरा न कदाचित् भविष्यति। नमो जदक्षरं मात्रहीनं च भवेत् पूर्णं भवतु तं सर्वं तं प्रसादत् जनार्दन। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं मया देव परिपूर्णं तदस्तु मे। ॐ खोडः शनिश्चर वक्रच्छाया हृदयनन्दनः मार्तण्ड जतस्था सौरीं पातङ्गी ग्रहनायक ब्रह्मन्न क्रूरकर्मा च नीलवस्त्रहञ्जनद्युति तदोसेतानि नमानि प्रणतोरुत्थाय जः पठेत् विषमस्तोऽपि भगवान् सुप्रीतस्य जायते। गार्गश्च कौशिकश्चैव पिप्पलाद महामुनिः शनैश्चर कृतान् दशान् नशयन्ति त्रयस्मिताः कोनस्तः पिङ्गल बभ्रुः वृषो रौद्रहन्तो को यमः सौरिः शनैश्चर मन्दः पिप्पलादेन संस्तुत। एतानि दश नामानि जपे दशत्थ सन्निधौ शनैश्चर कृता पीरा न कदाचित् भविष्यति। नमो जदक्षरं मात्रहीनं च भवेत् पूर्णं भवतु तं सर्वं तं प्रसादत् जनार्दन। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं मया देव परिपूर्णं तदस्तु मे। ॐ खोडः शनिश्चर वक्रच्छाया हृदयनन्दनः मार्तण्ड जतस्था सौरीं पातङ्गी ग्रहनायक ब्रह्मन्न क्रूरकर्मा च नीलवस्त्रहञ्जनद्युति तदोसेतानि नमानि प्रणतोरुत्थाय जः पठेत् विषमस्तोऽपि भगवान् सुप्रीतस्य जायते। गार्गश्च कौशिकश्चैव पिप्पलाद महामुनिः शनैश्चर कृतान् दशान् नशयन्ति त्रयस्मिताः कोनस्तः पिङ्गल बभ्रुः वृषो रौद्रहन्तो को यमः सौरिः शनैश्चर मन्दः पिप्पलादेन संस्तुत। एतानि दश नामानि जपे दशत्थ सन्निधौ शनैश्चर कृता पीरा न कदाचित् भविष्यति। नमो जदक्षरं मात्रहीनं च भवेत् पूर्णं भवतु तं सर्वं तं प्रसादत् जनार्दन। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं मया देव परिपूर्णं तदस्तु मे।